भगवद्गीता एतामध्यायम् अक्षरब्रह्मयोगम् अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मम् किं कर्म पुरुषोत्तमा अधिभूतं च किं अधिदैवं किमुच्यते भियत्न्यकथम् कोत्र देहेऽस्मिन्मधुसूदन प्रयाणकाले च कथम् ज्ञेयोऽसि नियदात्मभि श्रीभगवानुवाच अक्षरम् ब्रह्म स्वभाव्योऽध्यात्ममुच्यते भूतभावोद्भव करो विसर्गकर्म सञ्चिता क्षरो भाव पुरुषश्चाधिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृताम्बर अन्धकाले च मामेव स्मरन्मुक्त्वा कले परं यप्रयाति या समद्भावम् यादिनास्त्यस्त्रसंशय यं यन् वाविस्मरन् भावम् त्यजत्यन्दे कले वरं तं तमेवैदिकौन्देय सदा तद्भावभावित तस्मा सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यर्पितमनोबुद्धिर् मामेवैशस्य संशय अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यम् यादिपार्थानुचिन्तयन् कविम् पुराणमनुशासितार अणोरणीयां समनुस्मरेध्य सर्वस्य धातारमचिन्त्यरूप आदित्यवर्णं तमस प्रयाणकाले मनसाचलेन भक्त्यायुक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सतम् परं पुरुषमुवैदि दिव्यम् यदक्षरम् वेदविदो वदन्ति विशन्ति यद्यतयो वीदराग यदिच्छन्दो ब्रह्मचर्यम् चरन्ति तत्ते पदं सङ्ग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्धन्याध्यायात्मन प्राणम् आस्तिदो योगधारणा ओमित्येगाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् य प्रयादि त्यजन् स यादि परमाम् गतिम् अनन्यचेदा सददम् यो मां स्मरति नित्यश पार्थ नित्ययुक्तस्य योगिना मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतम् नाप्नुवन्ति महात्मान संसिद्धिम् परमां गदा आब्रह्मभुवनालोक पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्देय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्त अहरद्ब्रह्मणो विदु रात्रिम् युगसहस्रान्ता तेहो रात्रविदो जना अव्यक्ताद्विक्तदय सर्व प्रभवन् रागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसञ्चे भूतग्रामस एवायम् भूत्वा भूत्वा प्रलीयते रात्र्यागमे वश पार्थ रागमे परस्तस्मात्तु भावो विक्तो विक्तास्तनाथना यस सर्वेषु भूतेषु नश्यल्सु न विनश्यति अव्यक्तोऽक्षर इत्युक्तम् माहु परमां गतिम् यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषस्य पर पार्थ भक्त्या अनन्यया यस्यान्दस्थानि ये भूतानि येन सर्वमिदम् ततम् यत्र काले त्वनावृत्ते आवृत्तिं चैव योगिना प्रयादितम् कालम् वक्ष्यामि भरदर्शभा अग्निज्योतिरः शुक्ल षण्मासा उत्तरायणम् तत्र प्रयादागच्छन्ति ब्रह्म ब्रह्मविदोजना धूमो रात्रिस्तथा कृष्ण षण्मासा तत्र चान्द्रमसं ज्योतिर् योगी प्राप्य निवर्तते शुक्लकृष्णे न गदीहेदे मते एकयात्यनावृत्ते अन्यया वर्तते पुनः नैदे पार्थ पार्थजानन् योगी मुह्यति कश्चन तस्मा सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तव सुजैव दानेषु यत् प्रतिष्ठम् विदित्वा योगी परं स्थानमुपैति चाद्यम् इति श्रीमद्भगवद्गीतासु वनिषन्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्ण अर्जुनसंवादे अक्षरब्रह्मयोगो नाम अष्ट ध्यायः ॐ नमो भगवते वासुदेवाय